ଯେ ଏଇ ନୂଆ ବୋହୂଟା କିଏ ଦେଖିଆ? କାଇଁ କାଇଁ ମ? ମିରର ଦେଖାଯାଉନି। ଏ ଫଟୋ ଉପରେ ଚିହ୍ନଟି ଦେଖିଆ ବାହାରୁଛି। ପାଉଡର ଲଗେଇଲୁ? ଯିବା। ଚାମଚ ଟାଣିବ। पापात्मा पाप संभवाता हिमं च पुण्डरीकाख्यं सर्वपापो हरोहरि सर्वक्लेशो हरोहरि सर्वं दुःख हरोहरि सर्वव्याधि हरोहरि। त्रिवारति गणपतिः गोविन्द गोवर्धन गीता गोमय गुरज गिरिसुता गङ्गाधर गौतम गायत्री सुमाधव। ओम श्रीराम पुरुषोत्तम नरहरि नारायण रक्षक श्रीनाथ करुणानिधि गिदपते जोगेश्वर माधव कंसारी धनुजन्तक हरि जगत प्राणा गम्भीर गोदावरी गन्धर्वागोपे गोकुलगणा कुर्वन्तु ते मङ्गल श्रीकुर्वन्तु ते मङ्गलम्। मङ्गलं भगवान् विष्णु मङ्गल मधुसूदनं मङ्गलं पुण्डरीकाख्यो मङ्गलं गरुडध्वज माधवो माधवं विष्णु माधवो माधवं हरे स्मरन्ते साधवान्। शशिवर्णं चतुर्भुज प्रसन्नावदनं ध्याय सर्वविघ्नं प्रशान्तये सुरमते सततकल्याणभाजं तत्र जायते पुरुषोत्तमजं नित्या व्रजामि शरणं हरि शङ्खचक्रदा प्राणिद्वारकालाय सुतो गोविन्दरघ्यमा शरणागतं विष्णोर्विष्णु विष्णुमध्येयाः पुनान विशिष्टे गोप्रदशे मासानुर्मासे पवित्राः नाशून्यमासे अधिप्रतिपदायालत्यायं दृद्धौ तृतीयायं दृद्धौ नामधेयनक्षेत्रे पराशरस्य पुत्र सन्धूत श्रीमान् मानसरञ्जन्दावश्रमणस्वधर्मपत्न्या मञ्जुश्री राजश्री नामधेय सद्याः प्रतिष्ठा समये धर्म अर्थ काम मुख्य चतुर्वर्ग भवप्राप्त्यार्थे पादस्य शिष्य पर्यन्त शिष्यस्य पादपर्यन्त रव्यादिनवग्रह गणनार्थे रविचन्द्र मंगलबुध बृहस्पति शुक्र शनि राहु केतु रव्यादिनवग्रह गणनार्थे कायिक वाचिक मानसिक आध्यात्मिक अधिभौतिक अधिदैविकाः गणनार्थे ग्रह दशा अन्तर्दशा शुक्र दशा उभयन्तर्दशा प्रत्यन्तर्दशा गणनार्थे अद्य श्री हवन कर्मण संकल्प काले रे भवन्त्यम् अस्मिन् संकल्पिते मया कर्मणि सिद्धिरस्तु। ज्यावन्तामयो शिव संकल्पमस्तु शुभं भवतु शुभानिर्भवतु भर्गवस्व गुरुजियादि अष्टादश मातृणेभ्यो मा भावयामि अत्र गुरुजियादि अष्टादश मातृणेभ्यो मा भावयामि आसने आसन्नमपद्ये पदासन्नम पदार्घ्यं स्वधा पञ्चामृतेन स्नापयामि शुद्धादुकेन मार्जयामि हृदयं द्वैर्नमः शिरसि पुष्पाणि लघुशतनासा प्रदेशे दीपं स्वाहा चक्षो प्रदेशे धूपं स्वाहा धूपदीपं ते प्रत्याचमन्योगं स्वधा विक्रमं रोगिण शिवचारणं चापकुण्ठनं धेनुद्रामहं द्रामृते कृत्या परमेतृणानि च ॐ भूर्भुवः स्वाहा ॐ कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात्। हे समृतं हरि ओम नमः शिवाय स्वाहा कपिलेश्वराय स्वाहा सिद्धेश्वराय स्वाहा जोगेश्वराय स्वाहा ओम मृत्युंजयाय स्वाहा खंडमणेश्वराय स्वाहा सर्वेश्वराय स्वाहा कुलेश्वराय स्वाहा जागेश्वराय स्वाहा भैरवेश्वराय स्वाहा वैद्यनाथाय स्वाहा मरनाथाय स्वाहा शंभुनाथाय स्वाहा मंशिधाराय स्वाहा राधाकृष्णाय स्वाहा ओम नमो कृष्णाय वृन्दाय विजन्नल्लभाय स्वाहा सन्तानगोपालाय लक्ष्मीनारायणाय स्वाहा उग्रं महाविष्णु ज्वान्तं सर्वतमुख नृसिंहं भीषणभद्रं मृत्युं मृत्युनाम्यं नृसिंहाय स्वाहा उग्रं नृसिंहाय स्वाहा नृसिंहाय स्वाहा नृसिंहाय स्वाहा भैरव नृसिंहाय स्वाहा सुरे नृसिंहाय स्वाहा।